नमस्ते प्रिय प्रेक्षकाः। अत्र कल्याणवर्मणः सारावल्ली इति ग्रन्थात् समुद्रतः 17 अध्याय श्लोकः चतुर्ग्रहयोग निरूपणम्। एषः श्लोकः अहमत्र भवतः पुरतः पठामि। भवन्तः प्रथममेव श्लोकमिमं पठन्तु। तेजस्वी वित्तयुक्तः स्त्रीलोलसाहसप्रियश्चपलः भौमगुरुशुक्रशनैः एकस्थैर्जायते हितवः। अतः श्लोकस्य व्याख्यानं कीदृशं भवतीति वयं चर्चां कुर्मः। योगेस्मिन् जातः नरः। अत्र योगे द्वौ शुभग्रहौ द्वौ पापग्रहौ च। शुभग्रहौ द्वौ आचार्यग्रहौ एव। आचार्यग्रहौ गुरु शुक्रौ स्तः। पापग्रहौ कुज मन्दौ च। येषां चतुर्णां योगात् जातः नरः कीदृशः भवति इति कल्याणवर्मा अत्र विशदीकरोति। अत्र योगेस्मिन् जातः तेजस्वी भवति। तेजः अस्य अस्ति इति तेजस्वी, सः तेजोयुक्तः पुरुषः भवति इत्यर्थः। पुनः सः वित्तयुतः भवति। वित्तेन युतः भवति वित्तयुतः, सः सम्पन्नः धनिकः भवति इत्यर्थः। पुनः सः स्त्रीलोलः भवति, स्त्रीषु लोलः भवति। स्त्रीविषये अस्य आसक्तिरस्ति इत्यर्थः। पुनः सः साहसप्रियः भवति, अस्य साहसे प्रियं वर्तते। साहसे प्रियः साहसप्रियः, अस्य साहसकर्मणि अस्य प्रियत्वमस्ति इत्यर्थः। अत्र साहसवान् इत्यस्य यत् कार्यं यः असमीक्ष्य करोति सः साहसवान् इत्यर्थः। पुनः सः चपलः भवति, चाञ्चल्ययुक्तः भवति, सः अत्यन्तं चपलयुक्तः भवति इत्यर्थः। स्त्रीविषये अस्य चापल्यमस्ति, स्वविषयेपि अस्य सः चञ्चलः भवति। अचञ्चलः न, अस्य चापल्यमस्ति। पुनः सः किदवः भवति। किदवः इत्यस्य कैवल्यम् इत्यर्थः। अन्यान् वञ्चयितुम् अस्य रतिः अस्ति, सः परेषां वञ्चयिता भवति इत्यर्थः। सः व्याजकर्मणि व्यापृतः भवति इत्यर्थः। धन्यवादः।